नमो नमः। आरब्धस्य कार्यस्य अन्तगमनं सर्वैः विद्यार्थिभिः सर्वाभिः विद्यार्थिनीभिः बहु कर्तव्यम्। एतत् सत्यं विद्यार्थिनः विद्यार्थिन्यश्च अहोरात्रं परिश्रम्य शुद्धादिकं कार्यं कुर्वन्ति। ये वृत्तौ अपि सन्ति ते अपि छात्राः एव स्वलक्ष्यं यथासमयं समाप्तुं प्रयत्नशीलाः सन्ति। एतत् अनुभूयते यत् कार्यकरणसमये बहु बाधाः समायान्ति, बहु यातना प्राप्यन्ते, मित्रैः कपटता, अधिकारिभिः छलं, शिक्षकैः असहयोगः, वस्तूनां दुष्प्राप्यता एवम् अनुभूयते। बहु असौविध्यं भवति इति अर्थः। अस्य आशयः एवं न भवति यत् बहु पीडाभिः बहु कष्टैः सम्मुखिनः छात्रः तत्कर्म परित्यजेत्, न। कार्यं वा साधयेत्, शरीरं वा पातयेत्, कार्यं सफलीकर्तुम् आवश्यकं भवति निरन्तरसाधनायाः। शरीरं क्षीणं भवेत्, विश्रामं नेतुं समयाभावः भवेत्। एतत् सर्वम् आत्मनः उन्नते मनुष्यः करोति। छात्रावस्था न तु सुखाय सेतुं वर्तते, न तु विलासेन समययापनं कर्तुं भवति। अयं समयः अध्ययनस्य समय, कठिनपरिश्रमकरणस्य समय, अध्यवसायस्य समय। अत्र सुखं परित्यज्य, आलस्यं परित्यज्य भवति चेत्, मित्राणि यदि बन्धुम् आत्मीयम् अनेकान् परित्यज्य एतत् कार्यं करणीयं भवति। यतोहि बहु सम्बन्धैः सम्बन्धितः जनः समयं न प्राप्नोति कार्यं कर्तुम्। अतः कार्यस्य करणाय या निष्ठा आवश्यकी भवति, तदर्थं प्रयत्नः करणीयः। केवलं कार्यं क्रियते इति कार्यं न करणीयं, कार्यं सम्यक्तया कृत्वा तस्य परिणामं प्राप्तुं, तस्य सुफलं प्राप्तुं प्रयत्नः यथाशक्ति यथामति करणीयः। अवश्यं क्षुरस्य धारायां चलनं यथा दुष्करं भवति,
कठिनपरिश्रमेण स्वलक्ष्यं प्राप्तुं तद्वत् कठिनं भवति। लक्ष्यं बहु कष्टकरं भवति लब्धुं, किन्तु तत् सर्वे प्राप्यते यैः कठिनपरिश्रमः कृतः। शरीरमाद्यं खलु धर्मसाधनं, यत् महाकविना कालिदासेन कथितं तत् सत्यम्। शरीरं परित्यज्य क्लिष्टस्य धर्मस्य आचरणं करणीयम्, अवश्यं तदाचरणं भविष्यति सुखं समृद्धिं सर्वं प्रदास्यति। तत् सर्वं मनसि सर्वदा स्थापयित्वा कार्यं न करणीयं। भगवत्समर्पितो भूत्वा क्रियते चेत् कष्टं न भविष्यति। मानः, अभिमानः, क्रोधः, द्वेषः एते दुर्गुणाः न शरीरमन्दिरं प्रविक्षन्ति। अतः शुद्धमनसा, शुद्धकायेन, शुद्धविचारेण, शुद्धबुद्ध्या ईश्वरं समर्पयित्वा आत्मानं कार्यं सम्यक्तया करणीयम्, पठनं सम्यक्तया करणीयं, शोधकार्यं सम्यक्तया करणीयं, परियोजनाकार्यं सम्यक्तया करणीयं, तत् कार्यं गृहे भवतु अथवा बहिः भवतु, प्रयोगशालायां भवतु अथवा शालायां भवतु, शोधः प्रशिक्षणकेन्द्रे भवतु अथवा सर्वकारी नैजी कर्मक्षेत्रेषु भवतु, सर्वत्र एव आत्मानं समर्पयित्वा कार्यं करणीयमिति कथनस्य आशयः। अन्तगमनं करणीयं, लक्ष्यं प्राप्तुम् अन्तगमनं करणीयं, तस्य मौलिकं सत्यं, तत्त्वं, तथ्यं च प्राप्तुं प्रयत्नः करणीयः। अवश्यं तत् सर्वं सुलभं भविष्यति इति आशयः। नमो नमः।